श्रीविष्णुपञ्जरस्तोत्रम्। हरिरुवाच। प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्खा मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच। प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्खा मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः। कात्यायन्या वृषध्वजा। नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच। प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा। नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच। प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलेषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। याम्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। याम्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। याम्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत् पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। याम्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो। आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ। अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। याम्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। याम्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो। त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलेषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। याम्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलेषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा। पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलेषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलेषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोषं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजिता। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं। दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच। प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। हरिरुवाच। प्रवक्ष्याम्यधुना एतद् वैष्णवं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्यं सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्णा पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दं नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्ना ऐशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां रक्ष शोकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा नैर्ऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन मां रक्षस्वाजित सदा नमस्ते स्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकोपार नमस्तुभ्यं महामीन नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरं कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतदुक्तं शङ्कराय वैष्णवं पञ्जरं महत्। पुरा रक्षार्थमीशान्याः कात्यायन्या वृषध्वजा नाशायामास सायेन चामरं महिषासुरं दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। श्रीगारुडे पूर्वखण्डे प्रथमांशाख्ये आचारकाण्डे विष्णुपञ्जरस्तोत्रं श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः।